ॐ नमो भगवते वासुदेवाय। अथ पञ्चमोऽध्यायः। नारद उवाच देवदेव नमस्तेऽस्तु भूतभावनपूर्वज। तद्विजानीहि यज्ञानमात्मतत्त्वनिदर्शनम् यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो। यत्संस्थं यत्परं यच्च यत्तत्त्वं वद तत्त्वतः। सर्वं ह्येतद्भवान् वेद भूतभव्यभवत्प्रभुः। करामलकवद्विश्वं विज्ञानावसितं तव। यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः। एकः सृजसि भूतानि भूतैरेवात्ममायया। आत्मन् भावयसेतानि नापराभावयन् स्वयम्। आत्मशक्तिमवष्टभ्य ऊर्णनाभिरिवाक्लमः। नाहं वेद परं ह्यस्मिन् नापरं न समं विभो। नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः। स भवानचरद्घोरं यत्तपः सुसमाहितः। तेन खेदयसेनस्त्वं पराशङ्कां प्रयच्छसि। एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर। विजानीहि यथैवेदमहं बुद्ध्येऽनुशासितः। ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितम्। यदहं चोदितः सौम्य भगवद्वीर्यदर्शने। नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः। अविज्ञाय परं मत्त एतावत् त्वं यतो हि मे। येन स्वरोचषा विश्वं रोचितं रोचयाम्यहम्। यथार्कोऽग्निर्यथा सोमो यथर्क्षग्रहतारकाः। तस्मै नमो भगवते वासुदेवाय धीमहि। यन्मायया दुर्जयया मा ब्रुवन्ते जगद्गुरुं। विलज्जमानया यस्य स्थातुमीच्छा मुया। विमोहिता विकथन्ते ममाहमिति दुर्धियः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च। वासुदेवात् परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः। नारायण परा वेदा देवा नारायणाङ्गजाः। नारायण परा लोका नारायण परा मखाः। नारायण परो योगो नारायण परं तपः। नारायण परं ज्ञानं नारायण परा गतिः। तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः। सृज्यं सृजामि सृष्टोः मीक्षयैवाभिचोदितः। सत्वं रजस्तम इति निर्गुणस्य गुणाश्रयः। स्थितिसर्गनिरोधेषु गृहीता मायया विभोः। कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः। बधनन्ते नित्यदा मुक्तं मायिनं पुरुषं गुणाः। स एष भगवान् लिङ्गैस्त्रिभिरेभिरधोक्षजः। स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः। कालं कर्म स्वभावं च मायेशो मायया स्वया। आत्मन् यदृच्छया प्राप्तं विबुभूषुरुपाददे। कालात् गुणव्यतिकरः परिणामः स्वभावतः। कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत्। महतस्तो विकुर्वाणा द्रजः सत्त्वोपबृंहितात्। तमः प्रधानस्त्वभवद् द्रव्यज्ञानक्रियात्मकः। सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा। वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा। द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो। तामसादपि भूतादिर्विकुर्वाणादभून्नभः।
तस्य मात्रा गुणः शब्दो लिङ्गं यद्द्रष्टृदृश्ययोः नभसोत विकुर्वाणा दभूत् स्पर्श गुणो निलः परान्वयाच्छब्दवांश्च प्राण ओजः सहो बलम् वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्श शब्दवत् तेजसस्तो विकुर्वाणा दासीदम्भो रसात्मकम् रूपवत् स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तो विकुर्वाणा दम्भसो गन्धवान् भूत् परान्वयाद् रसस्पर्श शब्दरूप गुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिका दश दिग्वातार्क प्रचेतोष्वे वहनीन्द्रोपेन्द्रमित्रकाः तैजसात्तो विकुर्वाणा दिन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वघ्राणदृग्जिह्वा वाग्दौर्मेढ्राङ्घ्रिपायवः ये दैते संगता भावा भूतेन्द्रियमनोगुणाः यदा यतन निर्माणे नासे कुर्ब्रह्मवित्तम तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजुर्ह्यदः वर्षपूगा सहस्रान्ते तदण्डमुदके स्वयं कालकर्म स्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्मा दण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्म छत्रमेतस्य बाहवः पूर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरषा महर्लोको महात्मनः ग्रीवायाञ्जनलोकश्च तपोलोकः स्तनद्वयात् मूर्धभिः सत्यलोकस्थो ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लिप्त मूरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्जा इति वा लोककल्पना स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पंचमोत्सवः श्रीकृष्णार्पणमस्तु।